सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। विश्वविजयी सिकन्दरः युद्धप्रियः आसीत्। सः अन्यमहाराजैः सह युद्धं कृत्वा तान् बन्धिनः करोति स्म। तेषां सैनिकान् दासान् करोति स्म। एवम् असङ्ख्याः सैनिकाः तस्य बन्धने स्थिताः दासाः सन्तः कार्यं कुर्वन्ति स्म। कदाचित् सिकन्दरस्य भूरिधनस्य आवश्यकता आपतिता। तदा सः तान् बन्धिनः उद्दिश्य उक्तवान्, मम दास्यतः मुक्तिं प्राप्तुम् अहं भवद्भ्यः एकम् अवसरं कल्पयामि। भवत्सु यः 1000 नाणकानि सम्पाद्य मह्यं समर्पयति सः दास्यमुक्तः भविष्यति। अत्र समीपे खनिः अस्ति। तत्र कार्यं कुर्वन्ति चेत् धनसम्पादनं कर्तुं शक्यते इति। बहवः एतत् अङ्गीकृतवन्तः। धनसम्पादनार्थम् अहर्निशं कार्यम् आरब्धवन्तः अपि। भोजनपानादिविषये अपि लक्ष्यम् अदत्वा निरन्तरं ते कार्यं कृतवन्तः। केषाञ्चित् दिनानाम् अनन्तरम् एकः युवकः 1000 नाणकानि आनीय सिकन्दरस्य सम्मुखे स्थापयित्वा तं नमस्कृतवान्। सन्तुष्टः सिकन्दरः, भवान् बन्धमुक्तः अस्ति, गन्तुम् अर्हति इति उक्तवान्। परन्तु सः युवकः न गतवान्। स्वसमीपे स्थितं कञ्चित् विकलाङ्गं दर्शयित्वा सः उक्तवान्, श्रीमन्, मम विमोचने त्वरा नास्ति। एषः सैनिकः बन्धमुक्तः भवतु इति। सिकन्दरः आश्चर्यचकितः सन् उक्तवान्, किमेतत्? किमर्थं भवान् परिश्रमं कृत्वा तस्य विमोचनम् इच्छति इति। सः युवकः, प्रभो, दैवीकृपया अहं सशक्तः अस्मि। परन्तु तं पश्यतु, तस्य एकः पादः नास्ति, एकः हस्तः अपि वक्रः। सः यावन्तं परिश्रमं करोति चेदपि 1000 नाणकानि सम्पादयितुं न शक्नोति। अतः सः इतः बन्धमुक्तेः स्वप्नमपि द्रष्टुं न शक्नुयात्। परन्तु तस्य वृद्धौ मातापितरौ तस्य प्रतीक्षायाम् एव भवतः। अन्तकाले वा तयोः समीपे स्थातुम् एषः अपि इच्छति एव। अहं तु पुनरपि कार्यं कृत्वा 1000 नाणकानि सम्पादयितुं कथमपि शक्नोमि। अतः कृपया तम् एव बन्धमुक्तं करोतु। तस्य विमोचनार्थम् एव अहम् एवम् अविश्रान्तं कार्यं कृत्वा एतानि नाणकानि सम्पादितवान् इति उक्तवान्। एतत् श्रुतवतः सिकन्दरस्य हृदयम् आर्द्रम् अभवत्। तस्य नेत्रे अश्रुपूर्णे जाते। सः तं युवकम् अभिनन्दन्, मित्र, भवतः सद्गुणेन विवेकेन च अहं नितरां सन्तुष्टः अस्मि। भवतः अपेक्षानुसारम् एतं बन्धमुक्तं करोमि। न केवलं तावत्, भवानपि अस्मात् क्षणात् एव मुक्तः अस्ति इति उक्त्वा तानि 1000 नाणकानि अपि तस्मै एव दत्तवान्।